हरिः ॐ आकृष्णेन रजसा प्रदमानो निवेशायान्नामृतां मर्याञ्ज हिरण्येन सविता रथेन देवो जातिभुवन निवशयन् एकचकरो रथोर्यस्य दिव्यः कनकभूषितः समे भवत सुपरेतः पदमहस्तो दिवाकरः आदिदेव नमस्तुभ्यां प्रसेत मम भास्कर दिवाकर नमस्तुभ्यां प्रभाकर नमोऽस्तु ते गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। ध्यानावाहनं समर्पयामि दिव्यचन्दनं त्वां गन्धर्वाघाणं स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजापितवान् यक्षमादमुच्चात दिव्यचन्दनं समर्पयामि। अक्षाण्णमे मादान्तैषावपरीया अदुखत अस्तोखत सवभानवोऽप्यवराणाविष्ठाय मोतीजो जान्वेन्द्रते हरे अक्षतान् समर्पयामि। अहिरिव भोगैः प्रज्येते वा हुञ्याया हेतेन्दरे बाधमानः हस्तगणोऽप्यशवाप्पयोणानिपितवान् पुमान् पुमाग्सां दरिपातुप्यशवताः हरिद्रा कुङ्कुमपरिमलद्रव्याणि समर्पयामि। अभिर्गुलालं समर्पयामि। पुष्पसमर्पणं जा ओखधेः प्रतिमोदधवाङ्पुखपावतेः प्रसुवरेः अशवा एव सायुतवारीरभ्येरुधाः पार इष्णवाः ऋतुकालोद्भवति पुष्पं समर्पयामि। अथ उपहार नैवेद्यं निवेदयामि।